राजा मार्तांडवर्मा भारतचरित्रे सुवर्णलिप्या लिखितं नाम अस्ति मार्तांडवर्मा महाराजस्य आधुनिक तिरुवितांकूर प्रदेशस्य स्रष्टा डच ईस्ट इंडिया संस्थायाः उपरि जेता एतादृशैः विशेषणैः प्रसिद्धः अस्ति महाराजः अनिरं तिरुनाळ् मार्तांडवर्मा। डच ईस्ट इंडिया संस्था अथवा वीओसी बृहती संस्था आसीत्। आंग्लजनानां ईस्ट इंडिया संस्थायाः अपेक्षया दशगुणितं शक्तिः आसीत्। एतावत् पर्यन्तं विश्वे याः संस्थाः आसन् तासु प्रबलतमा बृहत्तमा च आसीत्। अधुना प्रवर्तमानासु संस्थासु विंशतिः प्रथमस्तरीयाणां धनमूल्यं एतस्याः संस्थायाः धनमूल्यस्य समम् अस्ति। एतस्याः युद्धनौकाः अपि आसन्। सुगन्धद्रव्याणां व्यापारः एव लक्ष्यम् आसीत्, परन्तु अनेकवारं तत्सम्बन्धयुद्धेषु अपि अन्तर्भविता एषा। बहुषु देशेषु प्रवर्तमाना संस्था भारतदेशस्य दक्षिणभागे कोच्चीप्रदेशे अपि प्रवर्तमाना आसीत्। तिरुविदाम्कूर् प्रदेशस्य समीपे वेणाड् इति लघुराज्यस्य राजा आसीत् मार्तांडवर्मा। गच्छता कालेन समीपराज्याणि आर्जयन् नूतनं तिरुविदाम्कूर् राज्यं तेन स्थापितम्। तस्य प्राबल्यं दृष्ट्वा कोच्चीप्रदेशस्य व्यापारे विघ्नः भवेत् इति संस्था अचिन्तयत्। द्वयोर्मध्ये चर्चा जाता, परन्तु संस्थायाः व्यवस्थाम् अनङ्गीकृत्य युद्धं कर्तुं महाराजेन निश्चितम्। तस्मिन् काले एतस्याः संस्थायाः पुरतः लघुराज्यस्य युद्धप्रख्यापनम् अचिन्तनीयम् आसीत्। संस्था कोच्चीप्रदेशे उपलभ्यमानैः सैन्यैः महाराजेन सह युद्धम् अकरोत्। प्रथमयुद्धे महाराजस्य सैनिकनष्टः जातः, पुनर्चर्चा जाता। एकस्मिन् दिने अहं यूरोप् उपभूखण्डस्य उपरि अपि आक्रमणं करोमि इति उक्त्वा पुनः युद्धप्रख्यापनं कृतवान् वीरः महाराजः। संस्थायाः साहाय्यार्थम् अन्यदेशतः अधिकं सैन्यं युद्धार्थम् आगतम्। राजा तस्य सैन्यबलं विपुलीकृत्य कोळचल् प्रदेशे भूयमाने द्वितीययुद्धे सम्पूर्णविजयं प्राप्नोत्। वीओसी सेनापतिः तिरुविताम्कूर् कारागृहे बन्धितः। ततः डच् ईस्ट् इण्डिया संस्थायाः क्षयः आरब्धः, आङ्ग्लजनानाम् ईस्ट् इण्डिया संस्थायाः शक्तिः अवर्धत च।